गणानां त्वा त्वा गणानां गणानां त्वा गणपतिं गणपतिं त्वा गणानां गणानां त्वा गणपतिं त्वा गणपतिं गणपतिं त्वा त्वा गणपतिं हवामहे हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं हवामहे हवामहे गणपतिं गणपतिं हवामहे कविं कविं हवामहे गणपतिं गणपतिं हवामहे कविं गणपतिमिति गणापतिं हवामहे कविं कविं हवामहे हवामहे कविं कवीनां कवीनां कविं हवामहे हवामहे कविं कवीनां कविं कवीनां कवीनां कविं कविं कवीनां उपमश्रवस्तं उपमश्रवस्तं कवीनां कविं कविं कवीनां उपमश्रवस्तं कवीनां उपमश्रवस्तं उपमश्रवस्तं कवीनां कवीनां उपमश्रवस्तं उपमश्रवस्तमनित्युपमश्रवः ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पदे पदे ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पदे ब्रह्मणस्पदे पदे ब्रह्मणो ब्रह्मणस्पदा पदे ब्रह्मणो ब्रह्मणस्पदा पदा पदे पदानो नापदे पदानः आनशृण्वन् शृण्वन् आनशृण्वन् न शृण्वन् शृण्वन् न शृण्वन् रोदभिः रोदभिः शृण्वन् न शृण्वन् रोदभिः शृण्वन् रोदभिः रोदभिः शृण्वन् शृण्वन् रोदभिः सेद सेदोदभिः शृण्वन् शृण्वन् रोदभिः सेद रोदभिः सेद सेदोदभिः रोदभिः सेद साधकं साधकं सेदोदभिः रोदभिः सेद साधकं ओदभिरित्योदे साधनको साधनको सेद सेद साधनं साधनमिति साधनो यो वेदां ब्रह्मणा वेदामृतेनामृतां मुनें तस्मै ब्रह्मज ब्रह्मज आयुक्येत्तं प्रजां भगो भागदेन प्रणयते ब्राह्मणार्थे उद्धरे ब्राह्मणाय सर्वा देवता सर्वाधिदेवैनो देवताभिरुद्धरति यावदेवै देवतास्ताः सर्वान् ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्ना श्रीरङ्गे तदेता देवता प्रीणाति पर्याप्त्यानन्तराय सर्वस्तोमोदरात्रवुत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयते शतं देव शरदो वर्धमानयत्यभिनगरो भवति शतमिति शतं दीर्घमायुर्वर्धयेनावर्धयन्ति शतमेवमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुत्ताग्ने हविषादिशाना घृतप्रदेका घृतयानेः घृतप्रदेकामधृतारगव्यं विदेवपुत्रमभिरक्षणादिमम् सत्यास्सन्तु सन्तु सत्यास्सन्तु यजमानस्य यजमानस्य सन्तु सत्यास्सन्तु यजमानस्य सन्तु यजमानस्य यजमानस्य सन्तु यजमानस्य कामाः कामाः सन्तु यजमानस्य कामाः यजमानस्य कामाः कामाः यजमानस्य कामाः कामायते कामाः समस्त
मंत्रास्वलास्तुत्यास्तन्तु श्रीमन्तो महान्तो अनुगृह्णन्तु पुराणोक्तं परिपूर्णमस्तिभवन्तो प्रवन्तु श्रीमन्तो महान्तो अनुगृह्णन्तु आचन्दरधारार्को यजमानस्य वंश्याभिवृद्धिरस्तिभवन्तो प्रवन्तु श्रीमन्तो महान्तो अनुगृह्णन्तु यजमानस्य वृत्तिउद्योग व्यापार व्यवहारे जयकोत्तराभिवृद्धिरस्तु यजमानस्य गृहे निरन्तरो धनलक्ष्मी सहिताष्टलक्ष्मी नित्यनिवारसिद्धिरस्तु यजमानस्य गृहे मंगलकर कार्य आचरणदावलसिद्धिरस्तु यजमानस्य पुत्रस्य पुत्रिकस्य खण्डविद्या पारंगता सिद्धिरस्तु यजमानस्य मार्कण्डेय आयुष्याभिवृद्धिरस्तु यजमानस्य माता पितरो मार्कण्डेय आयुष्याभिवृद्धिद्वारा वज्र शरीर प्राप्तिरस्तु संध्यास्तु यजमानस्य कामाः त्रिमूर्त्यात्मक स्वरूपान्नवरवीर वेंकट सत्यनारायण स्वामी प्रसाद सिद्धिरस्तु दामोदरानुग्रह प्रसाद सिद्धिरस्तु पार्थवेश्वर स्वामी देवता संपूर्ण अनुग्रह प्रसाद द्वारा सकल काच निराटक सिद्धिरस्तु सभायै नमः स्वस्ति।